ಸುದ್ದಿ ಮಾರೆ ಪೂರ ಒಂದೇ ಫುಲ್ ಆಟೋ ಒಂಜಿ ಬಟನ್ ಉಂಡು. ಅವೆನ್ ಬಟನ್ ಗೆತ್ತಿಂದ ನಮ್ಮ ಒಂದು ಮಾತ್ರ ಹಾಕ್ತೀನಿ ಗೇಮ್ ಮಾತ್ರ ಕಿತ್ತೋಗ್ತೀನಿ ಐರಿಸ್ ಮಾತ್ರ ಹಾಕುದು ಮಾರೆ ಬೇಡ ಅಂದ. ಸರಿ ಸರಿ ಓಕೆ ಪುನೀತಿರೆ ನಮ್ಮ ನಿಮ್ಗೆ ಮ್ಯಾನುವಲ್ ಏನು ಅನ್ಕೋನು ಮ್ಯಾನುವಲ್ ಹೋಗಿನ ಆನಂದ್ ಅವು ಆಫ್ ಮಾಡ್ಕೊಂಡ ದಾದ ಆಫ್ ಮಾಡ್ಬೇಕಂದ್ರೆ ನಮ್ಮ ಗೇನ್ ಮಾತ್ರ ಹೋಗ್ತಾರೆ ಐರಿಸ್ ಮಾತ್ರ ಹಾಕುದು ದಯ ಓಕೆ ಓಕೆ ಸರಿ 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 ಅವ್ರು ಪ್ರಜ್ಞೆ ಯೂಸ್ ಮಾಡ್ತದೆ.
ಒಪ್ಪು ಐಫೋನ್ ಉಂಟು ನಾನು
रात्रिव्यक्षराजते वो रुद्रा देव्या अक्षभिः विश्वा अधिश्रियो ओदितान् ओर्वप्रा अमर्त्या निपतो देव्यो स्वतः ज्योतिषा वादते तलाः यदस्वसारमस्कृदोषसं देव्या आजते अपेतो हासते तलाः सानो अद्यजस्या भजन्यतजामन्नविक्ष्महि वृक्षे तपासतिं वजाः निग्रामासो अविक्षदति पद्मं दोदिपक्षिणाः निश्येनासश्चिदर्तिदाः यावजा वृक्ष्या अमृगैजपजस्ते तमोर्व्ये अथा नः सुतरा भवान् उपाभावेऽपि षत्तमः कृष्णं व्यक्तमस्तितान् उषा नटे पाजातजान् उपादेकान् वृणीष्वदोहितर्दिवः रात्रिस्तोमन्दजिज्ञुषे अहं रुद्रे शरदसो विश्चराम्य नहमारित्येरुत विश्वदेवैः अहं मित्रावरोढो वाभिवर्म्यहमिन्द्राग्नि अहमश्वितोभाम् अहं सोपामाहनसं विभर्म्यहं दुष्टारमुतपोषकम्भकम् अहं दादामित्रपीठं भविष्माते सुप्राव्ये जनानाय संपते अहं राष्ट्री सङ्गवानी वसूनाञ्जगितुषे प्रथमा जज्ञजानाम् तां मा देवाद्याददत्वदत्रा भूरिस्तात्रां भूरिज्ञा आदेशजन्तीम् मयासो अन्दामत्तज विपश्यादजः प्राणीदज ईं शृणोत्युक्तम् अमन्तगोपान्त अपक्षिजं दिशुधिश्रोतश्रुद्धिवं ते वदामि अहमेव स्वयमिदं वादामजुष्टं देवेभिरुतपानुषेभिः यं कापचेतं तामग्रं गृह्णामितं ब्रह्माण्डं तमृषन्तं सोमेधाम् अहं रुद्राय धनुरातानो विब्रह्मद्विजेतरापे हन्तपाकून् अहं जनाय समदं गृह्णाम्यहं द्यावा पृथिवी आविवेशाम् अहं सोमे वितरामस्य मूर्तन्मम योनिरत्स्वा अन्तः सामुद्रे ततो वितिष्ठे भवदान विश्वोदामून्द्यां दर्पणोपस्पृजामि अहमेव पाता इव प्रभां ज्ञानभामाना भवानान विश्वान् परो दिवा पर एता पृथिव्येता वादे महिना संवाभूवा
शिवः तस्य प्रकृतिरेतस्तजत्तमस्य महेश्वरः समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः धियं ददानां हृदायेषु शत्रावपराजितासो अपनिलाजन्ताम् ॐ देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायकी श्रीराजराजेश्वरी बहुपराक् ऋग्वेद प्रजय ऋग्वेद सेवाम् अवधारजाम् श्रीगुरुभ्यो नमः हरिः ॐ अग्निमीटे पुरोहितं यज्ञस्यादेव मृत्युजम् होतारं रत्नधातावम् अग्निपूर्वे भद्रशैविरेड्यो दोदानीरुताम् सदेव एह वक्षति अग्निना रजपष्टपद्मोषामेव दिवे दिवे यशसं वीरवत्तमम् अग्नेयं यज्ञमध्वरं विद्वतः परिबोधसि सजिद्देगे देवेषु गच्छति अग्निर्होता कविक्रातुः सत्यश्चित्रश्रावस्तमः देवो देवेभिरागावत् यदङ्गदाशुषे त्वमग्ने भद्रं कारयिष्यसि तवेदत्सत्यमङ्गिरः अपत्वाग्ने दिवे देवे दोषावस्तर्ध्यजापजम् नमो परं दयेवासि राजन् दमध्वराणां गोपाभृतस्य देवीम् वर्धामानं स्वेदमे सनप्यते वासुदवेग्ने सोपाजतो भावाम् स च स्वानस्वस्तये ॐ स्वस्ति देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायकी श्रीराजराजेश्वरी बहुपराक् यजुर्वेदप्रजे यजुर्वेदसेवाम् अवधारयाम् नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति यगेवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति यगेवं वेद यो सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति ॐ स्वस्ति देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायकी श्रीराजराजेश्वरी बहुपराक् सामवेदप्रजे सामवेदसेवाम् अवधारयाम् श्रीगुरुभ्यो नमः हरिः ॐ सप्तस्वरीतमस्तन्यो जगदेनुच्चराचरम् सञ्जीवति विश्वात्मा समे विष्णुप्रसीदतु ॐ नमः सामवेदाय सोमन्द्राजानं वारुणाम् अग्निवन्वारभामहे ओ वायि आदित्यं विष्णुं सूर्यं ओ वायि ब्रह्माणाञ्च ओ वायि ॐ स्वस्ति देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायकी श्रीराजराजेश्वरी बहुपराक्
अथर्ववेदप्रजे अथर्ववेदसेवाम् अवधारयाम्। श्रीगुरुभ्यो नमः। हरि ओम्। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्तुलम्बोदराजीकदन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। ॐ स्वस्ति। देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायके शास्त्रप्रजे श्रीराजराजेश्वरी बहुपराक् शास्त्रप्रजे शास्त्रसेवाम् अवधारयाम्। ॐ जन्माद्यस्य यतः ॐ शास्त्रयोनित्वात् ॐ स्वस्ति। देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायकीम् श्रीराजराजेश्वरी बहुपराक् पुराणप्रजे पुराणसेवाम् अवधारयाम्। श्रीगुरुभ्यो नमः। हरिः ओम्। ऋषिर्वाचाम् शक्रादजः सुरगणा निहते दिवीर्ये तस्मिन् दुरात्मनि सुरारिपदे च देव्याम् ताम् दुष्टवत्प्रणितनम् वृषरोधराम् सभाग्विप्रहर्षपदकोद्गमचारुदेहाः दिव्याजिजाततपिदम् जगदात्मशक्तिनिःश्रेषदेव गणशक्तिसमूहमूर्त्याम् तामम्बिकामिकलदेव महर्षि भोज्या भक्त्यानतास्मपि ददानि शुभानि सानः। ॐ स्वस्ति। देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायकी श्रीराजराजेश्वरी बहुपराक् अष्टकप्रिये अष्टकसेवाम् अवधारयाम्। श्रीगुरुभ्यो नमः। हरिः ओम्। अम्बा शाम्भवि चन्द्रमौळिरवदा परिटा उमा पार्वती काली हैवपती शिवा त्रिनयना कात्यायनी भैरवी सावित्री नवयौवना शुभगती साम्राज्यलक्ष्मी प्रदाम् चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा मोहिनी देवता त्रिभुवनी आनन्दसंदायिनी वाणी पल्लववाणि वेणुगरं मुरलीगानप्रजादोलिनी कल्याणी उडुराजबिम्बवदना धूम्राक्षसंहारिणी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बारूपरत्नकङ्कणधरी केयूरहारावली जाती चम्पकवैजयन्ति लहरी ग्रेवे जगैराजितः वीणा वेणुविनोदमण्डितकरा वीरासना संस्थिता चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी। ॐ स्वस्ति। देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटिब्रह्माण्डनायकी श्रीराजराजेश्वरी बहुपराक् सङ्गीतप्रिये सङ्गीतसेवाम् अवधारयाम्। ಬಲ್ಪೋ ಮೂಡುಂಡುಯೇ ನಿಲ್ಲಿ ದಕ್ಷೇತ್ರುಡುಯೇ ಬಂಗಾರದ ಸಿಂಗಾರದ ಸರಪಾರ್ದಿನ ದೇವಿ
ನಿಲಿಯಾತಿ ಜಾಗಡು ಬುಳ್ಳಿ ಬುಲ್ಪು ಮೂಡುಂಡು ನಿರಕರತ ಭೂಮೀಡು ತಾರೆ ಬಾರೆ ಬುಲೆಟ್ ಮಹಾದೇವಿನ ಬಲ್ಬುಯೇ ಜಿನಸು ತಿನಸು ದಲ್ಪ ಕನಸುಡು ಮನಸುಡು ರಾಜೇಶ್ವರಿನ ಬಲ್ಬುಯೇ ಮಹಾದೇವಿನ ಬಲ್ಬುಯೇ ರಾಜೇಶ್ವರಿನ ಬಲ್ಬುಯೇ ಬುಳ್ಳಿ ಬುಲ್ಪು ಮೂಡುಂಡುಯೇ ನಿಲ್ಲಿದ ಕ್ಷೇತ್ರುಡುಯೇ ಬಂಗಾರದ ಸಿಂಗಾರದ ಸರಪಾರ್ದಿನ ದೇವಿ ನಿಲಯಾತಿ ಜಾಗಡು ಬರವು ಸರವು ದಲ್ಪ ಧ್ಯಾನೋಡು ಧ್ಯಾನೋಡು ರಾಜೇಶ್ವರಿನ ಬಲ್ಬುಯೇ ಲಿಮಿನದ ಊರುಡು ನಿಲ್ಲಿದ ಕ್ಷೇತ್ರುಡು ರಾಜೇಶ್ವರಿನ ಬಲ್ಬುಯೇ ದುರ್ಗಾಂಬಿಕೆನ ಬಲ್ಬುಯೇ ರಾಜೇಶ್ವರಿನ ಬಲ್ಬುಯೇ ಬುಳ್ಳಿ ಬಲ್ಪು ಮೂಡುಂಡುಯೇ ನಿಲ್ಲಿದ ಕ್ಷೇತ್ರುಡುಯೇ ಬಂಗಾರದ ಸಿಂಗಾರದ ಸರಪಾರ್ದಿನ ದೇವಿ ನಿಲಯಾತಿ ಜಾಗಡು ಬಂಗಾರದ ಸಿಂಗಾರದ ಸರಪಾರ್ದಿನ ದೇವಿ ನಿಲಯಾತಿ ಜಾಗಡು ಬುಳ್ಳಿ ಬುಲ್ಪು ಮೂಡುಂಡುಯೇ देवदेवोत्तमे देवता सार्वभौमे अखिलाण्डकोटि ब्रह्माण्ड नायकीं श्रीराजराजेश्वरी बहुपराग नृत्यप्रिये नृत्यसेवाम् अवधारजा ये ही सौ
ಸರಿ ಗಮ ಪ ದ ಪ ಮ ಪ ದ ಪ ನಿ ಸ ಪ ನಿ ಸರಿ ಸರಿ ಗಮ ರಿ ಸ ಸ ಗ ಮ ರಿ ಸರಿ ಗಮ ಪ ಪ ರಿ ಸ ನ ಪ ಪ ಮ ರಿ ಸ ರಿ ಸರಿ ಗಮ ಪ ಸರಿ ಗಮ ಪ ದ ಪ ಮ ಗ ದ ಪ ನಿ ಸ ಪ ನಿ ಸರಿ ಸರಿ ಗಮ ರಿ ಸ ಸ ಪ ರಿ ಸರಿ ಗಮ ಪ ಹಿ ಮಾಂ ಶ್ರೀ ರಾಜರಾಜೇಶ್ವರಿ ಕೃಪಾಕರಿ ಶಂಕರಿ ಚಂಡಮುಂಡ ಭಂಡ ಕಂಡನಿ ಮಹಿಷ ಭಂಜನಿ ಜನರಂಜನಿ ನಿರಂಜನಿ ಚಂಡಮುಂಡ ಭಂಡ ಕಂಡನಿ ಮಹಿಷ ಭಂಜನಿ ಚಂಡಮುಂಡ ಭಂಡ ಕಂಡನಿ ಮಹಿಷ ಭಂಜನಿ ಜನರಂಜನಿ ನಿರಂಜನಿ ಪಂಡಿತ ಶ್ರೀ ಮುಹರಾಸ ಪೋಷಿಣಿ ಸುಭಾಷಿಣಿ ಕುಭೀಷಣಿ ವರಭೂಷಣಿ ಪಂಡಿತ ಶ್ರೀ ಮುಹರಾಸ ಪೋಷಿಣಿ ಸುಭಾಷಿಣಿ ಕುಭೀಷಣಿ ವರಭೂಷಣಿ ಪಾಹಿ ಮಾಂ ಶ್ರೀ ರಾಜರಾಜೇಶ್ವರಿ ಶಂಕರಿ ಪಾಹಿ ಮಾಂ ಶ್ರೀ ರಾಜರಾಜೇಶ್ವರಿ ಕೃಪಾಕರಿ ಶಂಕರಿ ಪಾಹಿ ಮಾಂ ಶ್ರೀ ರಾಜರಾಜೇಶ್ವರಿ ಶಂಕರಿ अखिलांड कोटि ब्रह्मांड नायकी श्री राजराजेश्वरी बहुपराग पंचवाद्य प्रिये पंचवाद्य सेवान्मवधारजा ओम स्वस्ति देवदेवोत्तमे देवता सार्वभौमे अखिलांड कोटि ब्रह्मांड नायकी श्री राजराजेश्वरी बहुपराग श्रुतिमौरि प्रजे श्रुतिमौरि सेवामवधारजा ओम स्वस्ति देवदेवोत्तमे देवता सार्वभौमे अखिलांड कोटि ब्रह्मांड नायकी श्री राजराजेश्वरी बहुपराग चक्रवाद्य प्रिये चक्रवाद्य सेवामवधारजा ओम स्वस्ति
ದೇವದೇವೋತ್ತಮೇ ದೇವತಾ ಸಾರ್ವಭೌಮ ವಿಕಲ
ಹಾಕಿದ ಬಲೆ ತಿಂಡಿ ಬಲೆ